सब्सक्राइब करें हमारा ऑफिशियल यूट्यूब चैनल और बेल आइकन दबाकर पाएं सभी नोटिफिकेशन। ओम श्री गणेशाय नमः। ओम सरस्वते देव्ये नमः। ॐ मङ्गलं भगवान् विष्णो, मङ्गलं गरुडध्वजं, मङ्गलं पुण्डरीकाक्ष, मङ्गलायतनो हरे, अथाहात्रेयात्मन्यम्। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। हस्तो प्रक्षालनं गोविन्दाय नमो नमः। अतः शुद्धिकरणम्। ॐ अपवित्रा पवित्रो वा सर्वावस्थां गतोऽपि वा या समरेत पुण्डरीकाक्षं सायवेन्दरा शुचि। ॐ पुण्डरीकाक्ष पुनातु। ॐ पुण्डरीकाक्ष पुनातु। ॐ पुण्डरीकाक्ष पुनातु। अतः पवित्रे धारणम्। ॐ पवित्रेतो वैष्णव्यो सवितुर्वाह प्रसव उद्पुनः चिदरेण पवित्रेण सूर्यरश्माभिः तस्या ते पवित्रपते पवित्रपोतया जगामः पुनेत च केयम्। अथः आसनशुद्धिविनियोगः। ॐ ऋत्विति मन्त्रस्य मेरो पृष्ठर्षिः शुत्रं छन्दा कूर्मो देवता आसनशोदिने विनियोगः। अथः पृथ्वे भोजनम्। ॐ पृथ्वे त्वादिता लोकाधिवेदं विष्णुनादिता त्वञ्जदारे महादेवे पवित्रं कुरु चासनम्। ॐ पृथ्वे देव्ये नमः। दारशक्त्ये नमो नमः। गन्धाक्षतपुष्पाणि समर्पयामि। अतः शिखावन्दनम्। ॐ जद्यरूपिणि महामाया दिव्यतेजसमन्विते तिष्ठदेवे शिखामध्ये तेजो वृद्धि कुरुश्च मे। अथः गुरुध्यानम्। ॐ गुरुर्ब्रह्म गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ अखण्डमण्डलाकारं भक्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ॐ ध्यानमूलं गुरुर्मूर्ते पूजामूलं गुरुपदम् मन्त्रमूलं गुरुर्वाक्यं मोक्षमूलं गुरुकृपा। ॐ सद्गुरुपरमात्मने नमः। गन्धाक्षतपुष्पाणि समर्पयामि। अथः कुलदेवतापूजनम्। ॐ कुलानां शुभदाशन्त सर्वदा कुलवर्धनम्। आयुर्बलं यशो देहे कुलदेवाय नमोऽस्तुते। ॐ भूर्भुवस्वः कुलदेवताभ्यो नमः। गन्धाक्षतपुष्पाणि समर्पयामि। अथः धूपपूजनम्। ॐ वनस्पतिरसोद्भूत गन्धायो गन्ध उत्तम आगरा सर्वदेवानां धूपोऽयं प्रतिरेयत। ॐ ऊर्ववास्वधूपाय नमः। गन्धाक्षतपुष्पाणि समर्पयामि। अतः दीपपूजनम्। ॐ शुभं करोतु कल्याणम् आरोग्यं सुखसम्प्रदा आदं बुद्धिप्रकाशाय दीपयोदि नमोऽस्तुते। ॐ भूर्भुवस्वप्रत्यक्षदीपाय नमः। गन्धाक्षतपुष्पाणि समर्पयामि। अतः शान्तिपाठः।
हरिः ॐ वज्रं जगन्नेभिः श्रूयामदेव वज्रं भजेमाक्षभिरङ्गे सुष्ठुवाचनो विर्मसि महि देवहितं यदायुः शतमिन्नु शरद आन्तिदेवायतरानश्च करायरसं धनूनां पुतरासो यतरा पितरो भवन्ति मानो मदेहारेकत युगन्धः अदितिजो अदितिरन्तरिक्षमदिति माता स पिता स पुतरः विश्वे देवा अदितिः पञ्चजन आदित्यादमधितनितं मान्द्याः शान्तिरन्तरिक्षगन्देवृतवेदान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिविश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्ति यतो यतः समीहसि ततो नो अवयं गुरो यन्नः गुरु प्रयोगो वयन्नः पशुभ्यः सुशान्तिर्भवतु ॐ श्रीमन्महागणाधिपते नमः ॐ लक्ष्मीनारायणाभ्यं नमः ॐ उमामहेश्वराभ्यं नमः ॐ वाणीर्नगरभाव्यो नमः ॐ सतीपुरन्दराभ्यो नमः ॐ मातृपितृचरकबलेभ्यो नमः ॐ इष्टदेवताभ्यो नमः ॐ कुलदेवताभ्यो नमः ॐ ग्रामदेवताभ्यो नमः ॐ स्थानदेवताभ्यो नमः ॐ वासुदेवताभ्यो नमः ॐ सर्वेभ्यो देवेभ्यो नमः ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ सिद्धिबुद्धिचैताय श्रीमन्महागणाधिपते नमः एतत् कर्मप्रधानदेवता श्रीशिवघोषितां सदाशिवाय नमः अतः सङ्कल्पं कुर्यात् ॐ विष्णुर्विष्णुर्विष्णो श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञः प्रवर्तमानस्य अद्य श्रीब्रह्मणो निदित्याप्रादि विष्णुपदे श्रीश्वेतवाराकल्पे वेवसवन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे बोधावतारि भूलोके जम्बूद्वीपे वार्धखण्डे वार्धवर्षे आर्यावरतान्ध्रदेशे जम्मूप्रदेशान्तर्गतरं सुक्षेत्रे शिवघोडीदेवस्थाने विरोधकृतनाम संवत्सराणाम् अमुक्कायिने सूर्य उत्तराणि उत्तरगुलार्द्रितोः वसन्त ऋतु मासोक्तमे मासे चैत्रमासे कृष्णपक्षे अध्यायां तितोः चतुर्थ्यां ततो अमुकवारवाश्रितायां रविवारवाश्रितायाम् अमुकमुग्गोत्रोत्पन्नस्यामुकमुक्षरमाहं श्रुते स्मृति पुराणोक्तफलप्राप्त्यर्थं विशेषताः स्नातं धर्मप्रचारकारेषु चशूलावप्राप्त्यर्थं समस्तप्राणिनां कल्याणार्थं श्रीशिवघोडीसां सदाशिवप्रीत्यर्थं च षोडशोपचारपूजनपूर्वकरुद्रसुक्तभिषेकसहितस्य सायाकालारातिज्ञं च करिष्ये तत्रादौ निर्विघ्नताः संसिद्ध्यर्थं महागणपती गौरीस्मरणं ध्यानं सहितं समस्तेतिस्कोटिदेवीदेवतानां शङ्खघण्टादिपूजनं च करिष्ये अतः गणेशम्बिकयो पूजनं हरे ॐ गणानन्दगणपते गङ्गवामहे प्रियानन्द प्रियपदे गङ्गवामहे निधे नन्द निधिपदे गङ्गवामहे
वसो मम अहमजानि गलवदं मातमजाति गलवदं नमो जनेभ्यो गणपतिवजवो नमो नमो व्रातेभ्यो व्रातपतिवजवो नमो नमो कृतेभ्यो कृतपतिवजवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यो नमो नमः ॐ अम्बे अम्बिके अम्बालिके नमः नयतिरचनः सत्त्वकः सुवदरेकाङ्गां व्यवासनम् ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि ॐ पाद्योपाद्यं हस्तो अर्घ्यं मुखे आत्मनं सर्वाङ्गेषु शरीरे स्नानं जलं समर्पयामि अथाः पञ्चामृतस्नानम् ॐ पञ्जनयाः सरस्वतेमभयन्ति ततो दशः सरस्वते दो पञ्चदासो ते सेवावसरित ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यो नमः पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानं तेषु दोदक समर्पयामि तदान्ते आचमनं जलं समर्पयामि अथाः वस्त्रम् ॐ जुवासुवासः परिवेत आकाश उष्ण भवति जजमानः तं देरादः कवच उनन्दे सदायो मनसा देवयन्तः ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यो नमः वस्त्रं समर्पयामि वस्त्रान्ते आचमनं जलं समर्पयामि अथाः यज्ञोपवीतम् ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेजसदं पुरोतम् आजोचमग्रं रतिमाञ्जजोप्रं यज्ञोपवीतं बलमस्तु तेज ॐ भूर्भुवस्वः श्रीगणेशमहागणाधिपते नमः यज्ञोपवीतं समर्पयामि यज्ञोपवीतान्ते आचमनं जलं समर्पयामि अथाः उपवस्त्रम् ॐ सुजातो ज्योतिकासः शर्म भरोतम स्वाहा वासो अग्ने विश्वरूपाग सम्यग्स्वाभिवावसो ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यो नमः उपवस्त्रं समर्पयामि उपवस्त्रान्ते आचमनं जलं समर्पयामि अथाः चन्दनं विलेपनम् ॐ शिरे गण्डचन्दनं देव्यां गण्डाय समनाहरम् विलेपनं स्वराचेष्टाचन्दनं हृदगृहतम् ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यो नमः चन्दनं विलेपनं समर्पयामि अथाः अक्षतः ॐ अक्षन्मिमन्ताः वा प्रया अधोगता अशोगता स्वभाव प्राणविष्टाय मतिजोजानरिन्दराते हरि ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यो नमः अक्षतानि समर्पयामि अथाः पुष्पमालम् माल्यादीनि सुगन्धिनि माल्यादीनि वे प्रभो मयानि तानि पुष्पाणि गृहाणं परमेश्वर
ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यो नमः पुष्पमालं समर्पयामि आतः दुर्वाङ्कुरङ्गों काण्डोत्काण्डोत्परोहन्ति परगा परखास्वरि एवा नो दुर्वे प्रदनो दहद्रेण शतेन च ॐ भूर्भुवस्वः श्रीगणेशश्रीमन्महागणाधिपते नमः दुर्वाङ्कुरं समर्पयामि अतः गणेशम्बिकयोः प्रार्थनम् गणादिदेवितं कपेतयम्बो बलचारुवचनम् उमादुतं योगविनाशकारकं नमामि विघ्नेश्वरपादभञ्जनम् ॐ मकरतुण्डमहाकाय सौरकोटे समर्पय निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ॐ सर्वमङ्गलमाङ्गले शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोस्तुते ॐ भूर्भुवस्वः श्रीगणेशाम्बिकाभ्यो नमः प्रार्थनापूर्वगन्धाक्षतपुष्पाणि समर्पयामि ॐ नदीश्वराय नमः ॐ वीरभद्राय नमः ॐ स्वामी कार्तिकाय नमः ॐ कुबेराय नमः ॐ कीर्तिमुखाय नमः ॐ सर्पेभ्यो नमः ॐ समस्ते त्रिस्कोटिदेवीदेवताभ्यो नमः एतद् कर्म प्रधानदेवता श्रीशिवगौडीसा शिवाय नमः अथः शङ्खपूजनम् ॐ बं पञ्जयन्याय विद्महे पद्मगर्वाय धीमहि तन्नो शङ्ख प्रचोदयात् ॐ भूर्भुवस्वः शङ्खाय नमः गन्धाक्षतपुष्पाणि समर्पयामि अथः घण्टापूजनम् ॐ आगमनार्थं तु देवानां गमनार्थं तु रक्षताम् आदौ गण्डा एवं नित्यं देवता त्वं लाञ्छनम् ॐ भूर्भुवस्वः घण्टाय नमः गन्धाक्षतपुष्पाणि समर्पयामि अथः न्यासः ॐ नमः शिवाय हृदयाय नमः ॐ नमः शिवाय शिरसे स्वाहा ॐ नमः शिवाय शिखाय वसत् ॐ नमः शिवाय कवचाय ॐ नमः शिवाय नेत्राय वसत् ॐ नमः शिवाय अस्त्राय फट अतः शिवध्यानम् ॐ ध्याय नेत्रमहेशं रजतगिरिनिवं चारुचन्दावतंसम् रत्नादिभूयलाङ्गाम्बरसुमृगवरा वीतिहासाम्रसननम् पद्मासीनां समन्दादुतिमरग्ने व्याघ्रकेतम्बदानम् विश्वादं विश्ववन्दनं निकलवयहरं पञ्चवक्त्रं त्रिनेतरम् ॐ भूर्भुवस्वः श्रीशिवगौडीसां सदाशिवाय नमः ध्यानाते बिल्वपत्रं समर्पयामि अतः आवाहनम् हरेः ॐ मानवते रुद्रमन्यवतोतये कवे नमः बाहुव्यामोदते नमः ॐ भूर्भुवस्वः श्रीशिवगौडीसां सदाशिवाय नमः आवाहनार्थे पुष्पं समर्पयामि अतः आसनम् ॐ जाते रुद्रशिवादनोरघोरपापकाशिने दयानसन्वासन्दमया गिरिदन्दाभिजागजेः ॐ भूर्भुवस्वः श्रीशिवगौडीसां सदाशिवाय नमः आसनार्थे बिल्वपत्रं समर्पयामि
अतः पद्यम ओम यामि गंगेरे चंदा सेवे वचसावे शिवांगेरे तदांगोर माहे गंगे हे पुरो गंजगता ओम बोर्भवा स्वा श्री शुकोडी साम सदा शिवाय नमः पादो पादम यलम समर्पयामेह अतः अर्घ्यम ओम जीवेन वचसा त्वा गिरिता च वदामसि दधानः सर्वमि जगदयम् च गोसुमना असत ओम भोर्भुवः स्वः श्री शुकोडीजाम् सदा शिवाय नमः हस्त्यो अर्घ्यम् समर्पयामि अतः आत्मनम्यम् ओम अत्यभोजधि वक्ता प्रथमो देव्यो विकका अहेन्द्रम्बयन्दर्वाजुजातो दण्डोदराजे परासुवा ओम भोर्भुवस्वा श्री शिवोडीसां सदा शिवाय नमः आत्मनं जलं समर्पयामि अतः स्नानम् ओम् अदोजताम्र अरुणोदरो सुमङ्गलः येन गोरुद्र अवेजो दिग्जितः सहस्राक्षो मे काक हेड इमहे ओम् भोर्भुवः स्वः श्री शुकोडीसां सदा शिवाय नमः स्नानम् जलम् समर्पयामि स्नानम् ते आत्मनम् जलम् समर्पयामि अथः पया स्नानम् ओम् पयः पृथिव्यम्बयो गदेको पयो दिव्यन्तरिक्षे पयोदाः पयसदेः प्रतिदः सन्दमयम् ओम् भोर्भुवः स्वः श्री शिवकोडीसां सदा शिवाय नमः पयासनानिम् समर्पयामि पयासनानन्दे शुतोदक समर्पयामि तदन्ते आत्मनम् जलम् समर्पयामि अतः दधि स्नानम् ओम् दधि क्रावणो अकारिकम् जिष्णो रजस्यावादिनः सर्वे नो मुखाकृत प्राण आय गोगेतारिखत ओम भोर्भुवः स्वः श्री शिवकोडीसां सदा शिवाय नमः दधिस्नानम् समर्पयामि दधिस्नानन्ते शुद्धोदक समर्पयामि तदन्ते आचमनम् जलम् समर्पयामि अतः घृतस्नानम् ओम् घृतम् मेमेक्य घृतमस्य जोने घृते श्रुतो घृतम् मत्यदाम आनुगवदाम वः मोदयित्वा स्वाहा कृतम् मृक्ष वा वचे हव्यम् ओम् भोर्भुवः स्वः श्री शिवकोडीसां सदा शिवाय नमः घृतस्नानम् समर्पयामि घृतस्नानन्दे शुतोदक समर्पयामि तदान्ते आत्मनम् जलम् समर्पयामि अतः मधुस्नानम् ॐ मधुवातारिताय ते मधोदरञ्जन्दवः माध्वेनः सन्द ओगदे मधो नक्तामुदगदो मधुमधुपादेकारजः मधुद्य अधुनः पिता मधुमानो वनस्पति मधुमा अस्तु गोर्यः माध्वेर्गावो भवन्तु नः ओम् भोर्भुवः स्वः श्री शिवकोडीसां सदा शिवाय नमः मधुस्नानम् समर्पयामि मधुस्नानन्ते शुतोदक समर्पयामि तदान्ते आत्मनम् जलम् समर्पयामिः अतः शक्रास्नानम् ओम् अपागोरसमुदवायद्गोदोरसन्दागोसमाहितम् अपागोरसयोरसम्ब गृहाणायुतम् उपायाम गृहतो सिन्दराय त्वायुषम् गृहम् एकते जो निरन्दराय त्वायुष्टा त्वम् ॐ भोर्भुवः स्वः श्री शिवकोडीसां सदा शिवाय नमः शरक्रासनानम् समर्पयामि शरक्रासनानन्दे शुतोदक समर्पयामि तदान्ते आत्मनम् जलम् समर्पयामि अतः पञ्चामृतस्नानम्
ओम पञ्चानदयाः सरस्वते मपेयञ्जे ददो ददः सरस्वते तो पञ्चदासो दे देववसरिता ओम भूर्भुवस्व श्री शिवकोटीशां सदाशिवाय नमः पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानं तेषु दोदक समर्पयामि तदन्ते आत्मनं जलं समर्पयामि आताः फलोदकस्नानम् ॐ जाः फलनेर आफल अपुष्पादपुष्पाणि बृहस्पते प्रसृतास्तानो मुञ्चन्तो हतः ॐ भूर्भुवस्वः श्री शिवकोटीशां सदाशिवाय नमः फलोदकस्नानं समर्पयामि फलोदकस्नानं तेषु दोदक समर्पयामि तदान्ते आत्मनं जलं समर्पयामि आताः विजयोदकस्नानं ॐ विजयन्दनः कपतिनो विशल्यो वानवाम् उत अनेजन्न जायको व आवृशाने कञ्जदेः ॐ भूर्भुवस्वः श्री शिवकोटीशां सदाशिवाय नमः विजयोदकस्नानं समर्पयामि विजयोदकस्नानं तेषु दोदक समर्पयामि तदान्ते आत्मनं जलं समर्पयामि अतः शुद्धोदकस्नानम् ॐ शुद्धबालः सर्वशुद्धबालो मणिबालसाजिनः श्वेताः श्वेतारुणस्ते रुद्राय पशुपदकर्णजमाभिलिता रुद्रा नमो रूपाः पर्यण्यः ॐ भूर्भुवस्वः श्री शिवकोटीशां सदाशिवाय नमः शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानन्ते आत्मनं जलं समर्पयामि अथ महा अभिषेकः ॐ भूर्भुवस्वः हरे ॐ मा नमस्ते रुद्रमन्यवतये नमः बाहुभ्यामुदते नमः जाते रुद्रशिवादनोरगोर पापकाजने दयानतन्वाजन्दमया गिरिदन्दाभिदागजेः रामे गोङ्गिरिदन्दहसेवर्गसवे जिवाङ्गिरिदाङ्गुरमाय गोङ्गेः पुरुकं जगदा जिवेन वदता त्वा गिरिसाक्षावदामदे जता नः सर्वमि जगदयमजगो सुमना अददा अद्यवजदधिवक्ता प्रथमो देव्योऽपि कदा अहिञ्ज सर्वां जम्भयन् सर्वाजुजातु धन्योदराजेः परासो वा असो यताम्रो अरुणोदपवरो सुमङ्गलः जय जैन गो रुद्रा अभिजोदिजोजितः सहस्राजोपेखा गो हेर ईमहे असो जो वज्रपतिनीलग्रीव विलोहितः उदेनङ्गोप अधिजन्नुधिजन्नुदार्यः सदृशो यादिनः नमस्तु नीलग्रीवाय सहस्राक्षाय मेरुगे अतो जे अद्यतवान् हन्ते व्योकरण्यमः प्रमुञ्जदन्वनुपयोरद्यो यम् योजते हसैकवः परातापगवो बभविजन्दनः सप्रदिनो विजल्यो वानवा उत अनिजन्न जायकव आवृद्याने गङ्गदेः दाते संहते भवते धनः दयास्मान् विश्वदग्नमाया परिभूय हरिते धन्मनो हेतिरस्मान् विनक विश्वतः अतो दयिकुलस्तवारे अस्मन्निदेहितम् अवदयादनिष्ठगो सहस्राक्षते कोदे निशल्यशल्यानमुदा शिवो नः सुमना भव नमस्त आयुधायान तदाय दिशवे ओवाभ्यामुदते नमो बाहुव्यं दवदन्वने मानो महन्दमुदमानो अर्भकं मानो चन्दमुदमानो
उक्षितं मानो वदेहे वितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररेणुका मानस्तो केतनये मान आयुके मानो गोकुमानो हस्वेकोरेणुकः मान विदा रुद्रमा विनो वदिर्यग्विग्वन्दः तदमिद्वाह वामहे ॐ त्र्यम्बकं जजामहे सुगन्धं भुजिवदनं उर्वारुकमिव वन्दनान्मित्योर्मुक्षीयमामृतात् ॐ नमः जम्बवाय च मयोभवाय च नमः शङ्कराय च मयुष्कराय च नमः शिवाय च शिवतराय च ॐ तत्पुरुषाय विद्महे महादेवाय धीमहे तन्नो रुद्र प्रचोदयात् ॐ नमः पार्वतीपते हर हर महादेव ॐ गौर्भवास्वा श्री शिवघोडीसां सदाशिवाय नमः महा अभिषेकाग्नानन्ते आत्मीयं जलं समर्पयामि अथाह वस्त्रम् ॐ अथोयोवतमदिनीलदेवो विलोहितः हुतेनाङ्गोपा अधिजन्नदिजन्नुदहार्यः सदृशो विनयादिनः ॐ भूर्भुवः स्वः श्री शिवगौडीसां सदाशिवाय नमः वस्त्रं समर्पयामि वस्त्रान्ते आत्मनं जलं समर्पयामि अतः यज्ञोपवीतम् ॐ नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अतोजे अजसवान् हन्तेभ्यो करण्यमः ॐ भूर्भुवः स्वः श्री शिवघोडीसां सदाशिवाय नमः यज्ञोपवीतं समर्पयामि यज्ञोपवीतान्ते आत्मनं जलं समर्पयामि अथाह उपवस्त्रम् ॐ सुजातो ज्योतिगासः जर्म परोदमासत् स्वाहा वासो अग्ने विश्वरूपागो संव्यजद्वाभिवावसो ॐ भूर्भुवस्त्वा श्रीगुडीसां सदाशिवाय नमः उपवस्त्रं समर्पयामि उपवस्त्रन्ते आत्मनं जलं समर्पयामि अथाह चन्दनं विलेपनम् ॐ प्रमञ्चदन्वन्द्वयोरत्नो यम्मा जाजते हसैकवः परातापगवो पप ॐ श्रीखण्डचन्दनं दिव्यं गण्डाजोसुमनोहरं विलेपनं दुराश्रेष्ठा चन्दनं प्रतिगृहतम् ॐ भूर्भुवः स्वः श्री शिवघोडीसां सदाशिवाय नमः चन्दनं विलेपनं समर्पयामि अथाह भस्मः ॐ त्रयायुगं यमदनेः गजवदयात्रायुगं जदेवे गोत्रयायुगं तन्नो अस्त्रयायुगं ॐ भूर्भुवः स्वः श्री शिवघोडीसां सदाशिवाय नमः भस्मं समर्पयामि अथाह अक्षतः ॐ बृहश्च मे जावा च मे माका च मे तिला च मे मुक्ता च मे गलवा च मे प्रियङ्वा च मे नावा च मे श्यामाका च मे निवारा च मे गोधूमा च मे मधुरा च मे यज्ञेन कल्पन्तम् ॐ भूर्भुवः स्वः श्री शिवघोडीसां सदाशिवाय नमः अक्षतानि समर्पयामि अतः पुष्पमालम् ॐ विद्यन्दनः कविदिनो विजल्लुवानवोद अडीजन्नजलायिकवावृद्यानि गङ्गदे
ॐ माल्यादीनि सुगन्धिनि माल्यादीनि वे प्रभो मयानि तानि पुष्पाणि गृहाणं परमेश्वर ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः पुष्पमालं समर्पयामि अतः बिल्वपत्रम् ॐ नमो विल्वमिनेदगभिने द नमो वल्मिनेदवरुदिने द नमः दूताय च दुदसेनाय च नमो दुन्दव्याय च अनन्याय च ॐ त्रितलं त्रिगुणाकारं त्रिनेत्रं च त्रितायुधं त्रिधरं बाबसंहारं बिल्वपत्रं शिवार्पणम् ॐमखण्डे बिल्वपत्रे च पूजे शिवशङ्करम् कोटिकन्यामहादानं बिल्वपत्रं शिवार्पणम् ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः बिल्वपत्राणि समर्पयामि अतः दुर्वाङ्गुरन् ॐ काण्डात् काण्डावरोहन्ति परगः परगास्परि देवानो दुर्वे प्रदनो सहदरेण शतेन च ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः दुर्वाङ्कुरन् समर्पयामि अतः सुगन्धितद्रव्यम् ॐ त्र्यम्बकं जगामहे सुगन्धिं वदनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः सुगन्धितद्रव्यं समर्पयामि अतः नाणपरिमलद्रव्यम् ॐ अहेरिभोगेः पयेतिं बहुं जजाहेतिं परिवाधमानः हस्त अगरो विश्ववयोनानि वृतमान पुमान पुमागतं परिवाधो विश्वतः ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः नानापरिमलद्रव्यम् अबीरं गुलालं समर्पयामि अतः सिन्दूरम् ॐ सिन्दूरं सोवनं रक्तं सोवाक्यं सुखवर्धनं सुवदं गमदं चैव सिन्दूरं मृदुरेहतम् ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः सिन्दूरं समर्पयामि अतः धूपम् ॐ याते देवमिदुषं हस्ते भवते धनुः तयास्मान् विश्वदक्षिणाय परिभुज ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः धूपम् अग्रपयामि अतः दीपम् ॐ परिदीदन् मनोहेरिरसमान् विनक्तु विश्वतः अतो जयि कुरुस्तवारे अस्मन्निदेहितम् ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः दीपं दर्शयामि अतः नैवेद्यम् ॐ अवततया धनिष्ठगो सहदराक्षते खोदे निशल्यशल्यानामुखा शिवो नः सुमना भव ॐ नाभ्य आसीदन्तरिक्षगो शेष्णो दोः समवर्तत पदजम्भोमिति सह श्रोता तथा लोकाम् अकल्पयन्नः ॐ भूर्भुवस्वः श्रीशिवकोटि सां सदाशिवाय नमः नैवेद्यं समर्पयामि नैवेद्यान्ते आत्मनं जलं समर्पयामि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा अतः ऋतुफलम् ॐ याः बलनेर आबला अपुष्पायाजपुष्पाणे बृहस्पते प्रसृतास्तानो मुञ्जन्द्वागो हसः
ॐ भूर्भुवः स्वः श्री शिवकोटीतां सदाशिवाय नमः ऋतुफलानि समर्पयामि आताहता मूलम् ॐ नमत आयुधाय नाददाय ऋषभे ओमाभ्यामुदते नमः बाहुभ्यां दवदन्वने ॐ भूर्भुवः स्वः श्री शिवकोटीतां सदाशिवाय नमः मुखवात्रान्तिता मूलम् समर्पयामि सभी भक्तजन तीन बार उच्च स्वर में ओम का उच्चारण करेंगे अथारातिज्ञं पूजनम् ॐ ज्वालामालिन्यै नमः हरिं रत्नेश्वर्यै नमः गन्धाक्षतपुष्पाणि समर्पयामि ॐ आते पाथे गोरजः पितुर्प्रायदामभिः दिवः सदा ज्योति प्रयति वीतिष्ठा सा आतमेकं वदते नमः ॐ ज्वालामालिन्यै नमः ॐ प्रथमे गौरजे को वन्दना द्वितीये आदगणेश तृतीये धीमरोजारदा सवदे कार्य करुमहि सदा भवानी के दाहिने गौरीपुत्र गणेश सभी देव रक्षा करे महेश बोलो गणपति महाराज की जय जय गणेश जय गणेश जय गणेश देवा माता जगे पार्वती पिता महादेवा जय गणेश जय गणेश देवा माता जगे पार्वती पिता महादेवा एक दंत दयावंत चार भुजाधारी एक दंत दयावंत चार भुजाधारी मात संदोर सोवे मुझे की सवारी मात संदोर सोवे मुझे की सवारी जय गणेश देवा माता यंगी पार्वती पिता महादेवा हार चढ़े फूल चढ़े और चढ़े मेवा हार चढ़े फूल चढ़े और चढ़े मेवा लड्डूअन का भोग लगे संत घर सेवा लड्डूअन का भोग लगे संत घर सेवा जय गणेश देवा माता यंगी पार्वती पिता महादेवा तीनन को आँख देत को रिन को काया अंधन को आँख देत को रिन को काया बांधन को पुत्र देत निर्धन को माया बांधन को पुत्र देत निर्धन को माया जय गणेश देवा
माता यंगे पार्वती पितामह देव दीनन की लाज रखो शंभु सुत भारी दीनन की लाज रखो शंभु सुत भारी कामना को पूरा करो यज्ञ बलिहारी कामना को पूरा करो यज्ञ बलिहारी जय गणेश देवा माता यंगी पार्वती पिता महादेवा बोलो गणपति महाराज की जय ओम नंदीश्वराय नमः वीरभद्राय नमः स्वामी कार्तिकाय नमः कुबेराय नमः कीर्तिमुखाय नमः सर्पेभ्यो नमः श्री सीतारामचंद्राय नमः लक्ष्मणाय नमः हनुमते नमः ओंकाराय नमः त्रिशूलाय नमः शेषनागाय नमः भगवान विष्णु सुदर्शन चक्राय नमः समस्त 33 कोटि देवी देवताभ्यो नमः एतद कर्म प्रधान देवता श्री शिव घोरी साम सदा शिवाय नमः बोलो शिव शंकर भगवान की ओम जय जीवाय ओंकार स्वामी हर जीवाय ओंकार ब्रह्मा विष्णु सदा जीव भोले भोले नाथ महादेव हर दंगे आधार गरुड़ासन मृगवाहन साजे ओम हर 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 महादेव दो भुज चार चतर भुज सत भुज दे सोहे ओ भोला दास भुज दे सोहे संगे ओ मर हर महादेव करके मध्य कमंडल चार दजोल करता हो बाबा जय दजोल करता जग करता यज्ञ हरता जग करता यज्ञ हरता जग पालन करता हर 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 महादेव रमा विष्णु सदा जीव जान दे अविवेका ओ ज्ञान दे अविवेका प्रणव जर के महते ओ माजर के महते जे दीनो एका ओ मर हर महादेव
श्री में विश्वनाथ विराजत नंदो ब्रह्मचारी बोले नंदो ब्रह्मचारी नितायोट वो जल घावत पावजी की दर जन पावत मै माया तिवारी ओम हर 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 महादेव मात पिता तुम मेरे जरन पढ़ो मैं किसकी बाबा जरन पढ़ो मैं किसकी तुम बिन और न दूजा पाव बिन और न दूजा हाथ करो मैं जिंदगी ओ मर हर हर महादेव त्रिगुण स्वामी जी के आरती जो कोई नर गावे बाबा प्रेम सहित गावे कहत शिवानंद स्वामी मन वरत बोले नंद स्वामी मन वंजित बल पावे ओम हर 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 महादेव ओम जय शिवाय ओंकारा अमाने वाद शिवाय ओंकारा मने राट देवायंकारा ब्रह्मा विष्णु सदा शिव भोले भोले नाथ महाशिव हर दंगे आधारा ओम हर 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 महादेव बोलो शंकर भगवान की कर्पूर गौरम करुणावतारम संसार तारम बोधगेन्द्रहारम सदा वदन्तं हृदयारविन्द भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि जलीन शीतलीकरणं पुष्पे देवाभिवंदनम् ओम शंखमद्यार्चितं दोयं ब्रह्मिदं देवोपरि अंगलग्ने मनुष्यानां ब्रह्मत्यादिकं हरे ओम द्योः जान्तिरन्तरिक्षगौ जान्तिर्वृतवे जान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिविश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगं शान्तिः शान्तिरेव शान्तिः तामा शान्तिरेति सुशान्तिर्भवतो कल्याणमस्तु अथाः प्रदक्षिणाम् ॐ यानि कानि च पापानि जन्मार्थकृतानि च तानि तानि प्रशन्ति प्रदक्षिणा पदे पदे अथाः पुष्पाञ्जलिम् ॐ मागने नजन्यमायन्तदेव तानि धर्माणि प्रदमान्यासन्नातिहनाकं महिमानः जयन्त यत्रपूर्वे साध्याः सान्दिरेवाः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहे तन्नो दन्ते प्रचोदयात् ॐ कात्यायिनी च विद्महे कन्याकुमारी च धीमहे तन्नो दुर्गे प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहे तन्नो रुद्रा प्रचोदयात् ॐ नाना सुगन्धि पुष्पाणि यथा कालो भवानि च पुष्पाणि त्वमेव सर्वं मम देवदेव ॐ शान्तकारं भुजगजनं पद्मनाभं सुरेश्वरम्
విశ్వదారం గణనదాత్రిజం మేఘవర్ణం దివాంగం దిలక్ష్మికాంతంగమనేనం యోగిరజానగమే వందే విష్ణు భవ్యహరణం సర్వలోకేకం నారాయణం కృష్ణనామోదరం వాసుదేవం హరే శరణరం మాధవం గోపికావల్లవం జానకీనాయకం శ్రీరామచంద్రం వదే రాధికానాయకం శ్రీకృష్ణచంద్రం వదే ఓం హరే మురారీ వసుకే దులారే గోవింద గోపాల మాఖన్ కిశోరే జ్ఞానం ప్రదీ శరణం ప్రదీ విద్యం ప్రదీ శ్రీ భగవన్ నమస్తే ఓం సర్వే భవంతు సుఖినా సర్వే సంతో నిరామయ సర్వే భద్రాణి పశ్యంతు మహాకచ్చతు కవావ ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణమోచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే ఓం శాంతి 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 ఓం అథాః సమాప్రార్థనం ఓం అవాహనం నిదానామి నిదానామి సచరణం పూజా చైవనం క్రియాహీనం భక్తిహీనం సురేశ్వరా దత్తపూజితం మయా దేవా పరిపూర్ణం దదాస్తమే జదక్షరం పదం ప్రేష్టం మాత్రాహీనం జయత్పదేత సర్వాంశమిదం దేవా ప్రసిద్ధా పరమేశ్వర పాపహం పాపకర్మహం పాపాత్మా పాపసంభవాత్రాయి మాం పార్వతీనాథం సర్వపాపహరోహర కాల హర కష్ట హర దుఃఖ హర దరిద్ర హర అజ్ఞాన హర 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 హస్తే జలం కృత్వా ఓం అనేన పూజాకృతేన తేన శ్రీ శివ గౌరీ తాం సదాశివదేవతా అర్పణమస్తు ఓం తత్సత్ ఓం తత్సత్ ఓం తత్సత్ గురు శంకర భగవాన్ కీ జై గురియే శివ ఖోడీ వాలే బాబా కీ జై గురియే స్వామి జీ మహారాజ్ కీ జై బోలియే బాబా రమేష్ గిరి జీ మహారాజ్ కీ జై బోలియే అప్నే అప్నే గురు మహారాజ్ కీ జై గురియే కాశీ విశ్వనాథ్ కీ బోలియే అన్నపూర్ణా మహారాణీ కీ జై బోలియే కాల భైరవ్ జీ మహారాజ్ కీ జై బోలియే గంగా జమునా సరస్వతీ మహారాణీ కీ జై బోలియే వైష్ణు మయ్యా కీ జై బోలియే శివ ఖోడీ ధామ్ కీ జై బోలియే సత్య సనాతన్ ధర్మ కీ జై ధర్మ కీ జై హో ధర్మ కీ జై హో అధర్మ కా వినాశ హో అధర్మ కా వినాశ హో ప్రాణియో మే సద్భావన హో ప్రాణియో మే సద్భావన హో విశ్వ కా కళ్యాణ హో విశ్వ కా కళ్యాణ హో గౌ మాతా కీ జై హో గౌ మాతా కీ జై హో వారత్వరష్ మహాన్ హో వారత్వరష్ మహాన్ హో ఓం నమః పార్వతీ పతి హర హర మాధవి सब्सक्राइब करें हमारा ऑफिशियल यूट्यूब चैनल और बेल आइकन दबाकर पाएं सभी नोटिफिकेशन।